श्री ललिता त्रिपुरसुन्दरी हृदयम्। अस्य श्री महात्रिपुरसुन्दरी हृदयस्तोत्रमहामन्त्रस्य आनन्दभैरवऋषिः दैवी गायत्री छन्दः श्री महात्रिपुरसुन्दरी देवता ऐं बीजं सौं शक्तिः क्लीं कीलकं मम ललिता सहस्रनाम पारायण फलसिद्ध्यर्थे पाठे विनियोगः। ध्यानम् बालाव्यक्तविभाकरामितनिभां भव्यप्रदां भारती मीषत्पुल्लमुखाम्बुजिस्मितकरैराशा भवान्तापहम् पाशां साभयमङ्कुशं च वरदं सम्बिभ्रतीं भूतिदां भ्राजन्तीं चतुरम्बुजाकृत करैर्भक्त्या भजे षोडशीं सुन्दरी सकलकल्मषा सह कोटिकञ्जकमनीयकान्तिभृत् कोटिकल्पकृतपुण्यकर्मणा पूजनीय पदपुण्यपुष्करा शर्वरीश समसुन्दुराननाश्रीश शक्तिसुकृताश्रयाश्रिता सज्जनानं शरणीय सत्पदा सङ्कटे सुरगणैर्सुवन्दिता या सुरासुररणीजवान्विता सञ्जघान जगदम्बिकाजिता तां भजामि जननीं जगज्जननीं युद्धयुक्त दितिजान् सुदुर्जयान् योगीनां हृदयसङ्गतां शिवां योगयुक्तमनसां यतात्मनां जाग्रतीं जगति यत्नतो द्विजायां जपन्ति हृदि तां भजाम्यहम् कल्पकास्तु कलयन्ति कालिका यत्कला कलिजनोपकारिका कौलिकालिकलिताङ्घ्रिपङ्कजां तां भजामि कलिकल्मषापहम् बालार्कसन्तशूचिर्नी जतफकिरणैर्दीपयन्तीं दिगन्तान् दीपैकदीप्यमानान्दनुजदलवनानल्पदावानलाभाम् दान्तोदन्तोग्रचित्तां दलितदितिसुतां दर्शनीयां दुरन्तां देवीं दीनद्रचित्तां हृदि मुदितमना षोडशीं संस्मरामि धीरान् धन्यान् धन्त्री धनविद्रुतशिरोधूतधूल्यब्जपादाम् दृष्टां धराधराधो निनिद्धृतचपला चारुचन्द्रप्रभाभाम् धर्म्णां दोतोपहरान्द्ररणी सुरधवोद्धारिणी ध्येयरूपाम् धीमधन्यानि धन्यान् धानधदनवृतां सुन्दरीं चिन्तयामि जयतु जयतु जल्पयोगिनी योगयुक्ता जयतु जयतु सौम्य सुन्दरी सुन्दरास्या जयतु जयतु पद्मा पद्मिनी केशवस्य जयतु जयतु कामकालिनी कालकान्ता जयतु जयतु खर्वा षोडशी वेदहस्ता जयतु जयतु धात्री धर्मिणे धातु शान्तिः जयतु जयतु वाणी ब्रह्मणो ब्रह्मनन्द्या जयतु जयतु दुर्गा दारिणे देवशत्रो देवी त्वं सृष्टिकाले कमलभवभृता राजसी रक्तरूपा रक्षाकाले त्वमम्बा हरिहृदयधृता सात्विकी श्वेतरूपा भूरिक्रोधा भवान्ते भवभवनगता तामसी कृष्णरूपा एताश्चान्यास्त्वमेव क्षतमनुजमाला सुन्दरी
केवलाद्या समलशमनमेतद्देवी गोप्यङ्गुणज्ञे ग्रहणमननयोग्यं षोडशीयं खलुग्नम् सुरतरुसमशीलं सम्पदे पाठकावाम् प्रभवति हृदयाख्यं स्तोत्रमत्यन्तमान्यम् इति श्रीललिताहृदयस्तोत्रं सम्पूर्णम्।